परतत्त्वे सदा लीनो रामकृष्ण समाज्ञया यो धर्मस्थापनरतो वीरेशं तं नमाम्यहम् वीरेशं तं नमाम्यहम् गुरुर्ब्रह्मा गुरुर्विष्णुः गुरुर्देवो महेश्वरः गुरुः साक्षात् परब्रह्म तस्मै श्री गुरवे नमः। ह्यः अस्माभिः एतावत्पर्यन्तम् आगतम् नाम सूत्रभाष्याद्यनुगुणः एव अयं पक्षः इति। तत्र उच्चभागः कश्चन वर्तते, तस्यैव अन्तिमः नाम किञ्चित् किञ्च इदम् अबाधपापमत्वादि जीवस्य मुक्तौ मुक्तौ आगन्तुकञ्चेत् नास्ति अत्र हा, हम्म, इदं वक्तव्यं न च श्रुत्युपबृंहतस्य एतावतः सूत्रभाष्यवचनजातस्य ऐश्वर्यमज्ञानतिरोहितं सत् ध्यानात् अभिव्यज्यते इत्यवोचत्। शरीरिणः सूत्रकृतस्य यत्तु तदभ्युपेत्य तदभ्युपेत्योदितम् इत्युक्तहेतोः। भवतु संक्षेपशारीरकाणां पक्षः कः वर्तते? ईश्वरः प्रतिबिम्बः, मायाप्रतिबिम्बः ईश्वरः इति खलु संक्षेपशारीरकाणां पक्षः। तर्हि तेषां पक्षे नाम मुक्तः ईश्वरं प्राप्नोति वा शुद्धचैतन्यं प्राप्नोति वा? शुद्धचैतन्यभावमेव प्राप्नोति। नाम प्रतिबिम्बेश्वरवादपक्षे मुक्तस्य शुद्धचैतन्यभावापत्तिरेव वक्तव्या। एवञ्च इदानीं अतः इदानीं सूत्रे भाष्ये च स्पष्टं मुक्तप्राप्यं रूपम् ऐश्वररूपमेव, ईश्वररूपमेव मुक्तप्राप्यरूपम् इति स्पष्टं यदि उच्यते, तर्हि एतैः तद्विरुद्धतया संक्षेपशारीरिक आचार्यैः तद्विरुद्धतया कथं वक्तुं शक्यते चेत् तत्र तेषां वार्तिके एवं प्रतिपादितम्। ऐश्वर्यम् अज्ञानतिरोहितं ध्यानादभिव्यज्यते इति यदवोचत् तत् अभ्युपेत्यवाद एव। नाम अमुं पक्षम् अभ्युपेत्य इदं सर्वमुक्तं, वस्तुतः अयं सिद्धान्तो नास्ति इति तेषाम् अभिप्रायः इति तैः यदुक्तं। अभ्युपेत्यवादत्वम् इति संक्षेपशारीरकोक्तरीत्या अभ्युपेत्यवादत्वं युक्तं वक्तुम्। यतः स्पष्टम् अवगम्यते तत्र इदम् अयमेव सिद्धान्तः इति सर्वेषाम् अभिमतः इति अध्यायचतुष्टयेऽपि प्रदर्शितम्। यदि अभ्युपेत्यवादः स्यात् तर्हि एकत्र क्वचित् तथा स्यात्, किन्तु चतुर्ष्वपि अध्यायेषु तत्र तत्र दृश्यते अयं पक्षः, मुक्तप्राप्यं रूपम् ईश्वररूपमेव इति। अतः अस्य अभ्युपेत्यवादत्वं वक्तुं न युक्तम् इति अत्र वदन्ति। तस्मात् मुक्तानाम् ईश्वरभावापत्तेः ईश्वरभावापत्तेरवश्याभ्युपेयत्वात् एतदसम्भवः एव प्रतिबिम्बेश्वरवादे दोषः। एवञ्च प्रतिबिम्बेश्वरवादः यः वर्तते तस्मिन् पक्षे दोषाः उक्ताः, परिभाषायामपि उक्ताः। नाम जीववत् ईश्वरस्यापि प्रतिबिम्बत्वे उपाधिगतदोषाः प्रतिबिम्बे स्युः, प्रतिबिम्बस्य उपाधिपक्षपातित्वात्। एवञ्च ईश्वरस्य निर्दुष्टत्वं न स्यात्, दोषवत्वं स्यात् इति तत्र उक्तं खलु परिभाषायां।
तद्देव अत्रापि प्रतिबिम्बेश्वरवादे न मुक्तप्राप्यं रूपम् ईश्वररूपम् इति वक्तुं न शक्यते इति इति दोषः प्रतिबिम्बेश्वरवादे आगच्छति। अतः अयं दोषः प्रतिबिम्बेश्वरवादे तिष्ठत्येव। तदाहुः कल्पतरुकाराः न न मायाप्रतिबिम्बस्य विमुक्तैः उपसृप्यत विमुक्तैः उपसृप्यत मायाप्रतिबिम्बस्य ईश्वरस्य वक्तुं न शक्यते इति तस्मिन् पक्षे अयं दोषः भवत्येव। एतदसम्भवश्च एकजीववाद पारमार्थिकजीव जीवभेदवादयोरपि इति दोषः। तत्र एकजीववादः इति श्रुतः खलु। एकजीववादे यदि एकः जीवः मुक्तः तर्हि सर्वमुक्तिः। अतः अस्मिन् पक्षे मुक्तोपसृप्यत्वम् ईश्वरस्य इति वक्तुं न शक्यते। ईश्वररूपं मुक्तोपसृप्यं रूपम् इति वक्तुं न शक्यते। किञ्च पारमार्थिकः जीवः इति एतेषां पक्षः विद्यारण्यस्वामिनां पारमार्थिकः जीवः कश्चन वर्तते इति तस्मिन्नपि पक्षे न भवति। अथवा पारमार्थिकजीवो नाम इदं स्यात् इदानीम् अग्रे द्वैतिभिः उच्यते पारमार्थिकः ईश्वराद् ईश्वराद् विलक्षणः ईश्वराद् भिन्नः जीवः इति तस्मिन्नपि पक्षे अयं दोषः इति नाम अग्रे आगमिष्यति। अतः इदानीमेव सूचना दीयते एकजीववादे अयं दोषः पारमार्थिकः जीवः ईश्वराद् भिन्नः नाम ईश्वरात् ईश्वरात् इदानीं सिद्धान्ते जीवः ईश्वरात् भिन्नः नास्ति। अतः जीवस्य जीवत्वं यद्वर्तते तत् पारमार्थिकं न, तद् व्यवहारकल्पितमेव। एवञ्च जीवत्वमपि यत् पारमार्थिकं नाम जीवभेदः पारमार्थिकः इति ये वदन्ति तेषां पक्षे अयं दोषः भवत्येव। यतः पारमार्थिकः जीवः ईश्वरैक्यं प्राप्तुं न प्रभवति। यदि कल्पितभेदः वर्तते तर्हि ज्ञानेन कल्पितभेदनिवृत्तौ ईश्वरैक्यं वक्तुं शक्यते। किन्तु भेदः वास्तविकश्चेत् ज्ञानेन ईश्वरैक्यं न भवति। ईश्वरैक्याभावे ईश्वरं ईश्वररूपमेव मुक्तप्राप्यम् इति वक्तुं न शक्यते। सम्यक् इति अत्र दोषः प्रदर्शितः। तद् इदानीम् अग्रे किं चलति इति पश्यामः। यत्तु कैश्चित् द्वैतिभिरुच्यते। इदानीं किञ्चित् विशिष्टाद्वैतिनां खण्डनं चलति ईषत्। तेन अयं ग्रन्थः समाप्स्यते। पश्यामः अत्र किमुच्यते इति। यत्तु कैश्चित् द्वैतिभिरुच्यते भेदस्य पारमार्थिकत्वेन मुक्तौ जीवस्य ईश्वरभावाभावेपि तत्रापि ईश्वरे इव पृथक् अपहतपाप्मत्वादिगुणसम्भवात् अविरोधः इति। अत्र किं जीवेश्वरभेदः पारमार्थिकः। एतावत्पर्यन्तम् अस्माभिः किमुक्तं जीवेश्वरयोः कल्पितः भेदः वर्तते। ज्ञानेन अज्ञाननिवृत्तौ अज्ञानमूलकः भेदोऽपि निवर्तते। तथा च ईश्वरभावापन्नः सः जीवः अपहतपाप्मत्वादिगुणजातं प्राप्नोति इति। इदानीं तथा नाङ्गीक्रियते। अनयोः भेदः पारमार्थिकः। तथापि मुक्तौ किं भवति? मुक्तिकाले ईश्वरे यथा अपहतपापत्वादयः गुणाः सन्ति ते गुणाः जीवे अपि आगच्छन्ति। अवगतं वा? अनयोः ऐक्यं नास्ति। यतः पारमार्थिकः भेदः जीवेश्वरयोः। पारमार्थिकस्य भेदस्य निवर्तयितुम् अशक्यत्वात् मुक्तावपि जीवेश्वरौ भेदेनैव तिष्ठतः जीवे ईश्वरवत् अपहतपापत्वादिगुणजातम् आगच्छति इति। भेदस्य पारमार्थिकत्वेन मुक्तौ जीवस्य ईश्वरभावाभावेऽपि तत्रापि ईश्वरे इव पृथक् अपहतपाप्मत्वादिगुणसम्भवात् अविरोधः इति केचन वदन्ति। तत् तुच्छं, तन्नैव सम्भवति। तथा सति जीवस्य अपहतपाप्मत्वादिकम् अस्ति इति न तस्य ब्रह्मलिङ्गत्वम् इति शङ्कापरिहार अलाभेन उत्तराच्चेदाविर्भूतस्वरूपस्तु इति सूत्रविरोधात् ब्राह्मणजैमिनिः इति सूत्रे
जीवगतस्य अपहतपाप्मत्वादेः उपन्यासादिभ्यः इत्यत्र आदिशब्दार्थत्वेन परामर्शम् परेषामपि अभिमतस्य जक्षत्क्रीडनरोमाणः इत्यादि श्रुत्युदितस्य जक्षणादेश्च ब्रह्मत्वनिर्देशविरोधाच्च भेदे तेषां गुणानां सत्यत्वेन चितितन्मात्रेण इति सूत्रोक्तस्य मुक्तजीवानां मुक्तजीवानां चैतन्यमात्रत्वस्य एवमपि इति सिद्धान्तसूत्रे अङ्गीकारविरोधाच्च भवतु। अत्र मिलित्वा सर्वं कृतम् एकैकं उक्त्वा अग्रे गच्छामि। तत्र पश्यतु। इदानीं तथा सति जीवेश्वरयोः पारमार्थिकः भेदः इत्यङ्गीकारे जीवस्यापि अपहतपाप्मत्वादिकमस्ति इति न तस्य ब्रह्मलिङ्गत्वम् इति शङ्कापरिहार अलाभेन उत्तराच्चेदाविर्भूतस्वरूपस्तु इति सूत्रविरोधात् इति एकम्। तत्र अस्माभिः विचारः कुत्र आरब्धः? दहराधिकरणे दहर उत्तरेभ्यः इति उत्तरेभ्यो वाक्यशेषेभ्यः हेतुभ्यः दहराकाशः न न जीवः नापि भूताकाशः अपि तु परमात्मैव इति निर्णयः कृतः। तदनन्तरम् उत्तराच्चेत् उत्तरात् प्रजापतिसंवादात् इन्द्रप्रजापतिसंवादात् अपहतपाप्मत्वादिगुणजातं जीवेऽपि अस्ति। अतः अपहतपाप्मत्वादिगुणजातम् ईश्वरलिङ्गं न भवितुमर्हति इति शङ्कायाम् आविर्भूतस्वरूपस्तु जीवः यदा ईश्वररूपेण आविर्भवति ईश्वरभावापन्नो भवति तदा तत्र अपहतपाप्मत्वादिकम् आगच्छति न ततः पूर्वम्। अतः तत् ईश्वरलिङ्गमेव इति जीवेश्वरयोः ऐक्याङ्गीकारे एव तत्र शङ्कापरिहारः सम्भवति। अपहतपाप्मत्वादिकं ब्रह्मलिङ्गं न इति शङ्कायाः परिहारः कदा सम्भवति? जीवेश्वरयोः ऐक्याङ्गीकारे मुक्तौ जीवेश्वरयोः ऐक्याङ्गीकारे सम्भवति। यदि जीवेश्वरयोर्भेदेपि मुक्तौ जीवे अपहतपाप्मत्वादिकम् आगच्छति तर्हि तद् जीवव्यावृत्तम् ईश्वरलिङ्गं न स्यात्। इदानीम् उभयत्र सत्त्वे जीवव्यावृत्तम् ईश्वरलिङ्गं कथं भवेत्? इदानीं गन्धवत्वं पृथ्वीलक्षणम् इत्युक्तम्। यदि गन्धवत्वं जले वायौ च उपलभ्यते तत्र परिहारश्च न कृतः तावता तस्य पृथ्वीलक्षणत्वं कथं सम्भवति? आं वा न वा? नाम गन्धः जले वायौ च उपलभ्यमानोऽपि न भवति। तत्र पार्थिवांशे एव नाम जलसंयुक्तपार्थिवांशे एव गन्धः जले वायौ वा गन्धो नास्ति इति यावत्पर्यन्तं नोच्यते तावत्पर्यन्तं गन्धवत्वं पृथ्वीलक्षणम् इति वक्तुं न शक्यते खलु। एवमेव अपहतपाप्मत्वादिगुणजातं जीवे ईश्वरे उभयत्रापि वर्तते चेत् तर्हि अपहतपाप्मत्वादिकं जीवव्यावृत्तम् ईश्वरलिङ्गम् इति कथं वक्तुं शक्यते इति सूत्रविरोधः आगच्छति खलु। भाष्यविरोधो मास्तु सूत्रविरोधः आगच्छति। किन्तु सूत्रं प्रामाणिकत्वेनैव स्वीकुर्वन्ति ते द्वैतिनः। विशिष्टाद्वैतपक्षे अयं विचारः इति सूत्रविरोधः आगच्छति। किञ्च ब्राह्मेण जैमिनिरुपन्यासादिभ्यः इति सूत्रे जीवगतस्य अपहतपाप्मत्वादेः उपन्यासादिभ्यः इत्यत्र आदिशब्दार्थत्वेन परेषामपि अभिमतस्य जक्षत्क्रीडनरोमाणः इत्यादि श्रुत्युदितस्य जक्षणादेः ब्रह्मत्वनिर्देशविरोधाच्च। इदानीं किमस्ति? इदानीं ब्राह्मेण जैमिनिः इत्युक्तं खलु। नाम एतद् अपहतपाप्मत्वादिकं यद् वर्तते तद् अपहतपाप्मत्वादिकं तत् अपहतपाप्मत्वादिकं ब्राह्मं रूपम् इति सूत्रे उक्तं। ब्राह्मेण जैमिनिः ब्राह्मेण रूपेण अपहतपाप्मत्वादिना आविर्भवति इति तत्र उक्तम्। यदि ईश्वरगतम् अपहतपाप्मत्वादिकम् अन्यत् जीवे विद्यमानम् अपहतपाप्मत्वादिकम् अन्यत्
तर्हि ब्राह्मेण रूपेण आविर्भवति इति कथं वक्तुं शक्यते? तद् ब्राह्मं रूपं न। अवगतं खलु? इदानीं मुक्तजीवे यद् अपहतपाप्मत्वादिकम् आगच्छति तत् जीवस्यैव, नाम जीवस्य पृथक् उत्पद्यते। तर्हि तत् ब्राह्मं रूपं ब्रह्मसम्बन्धि इति वक्तुं न शक्यते। अतः ब्रह्मणि विद्यमानम् अपहतपाप्मत्वादिकम् अन्यदेव। अस्मिन् पक्षे नाम पारमार्थिकजीवः नाम जीवः परमार्थतः ईश्वरभिन्नः इत्यङ्गीकर्तृमते ब्राह्मेण जैमिनिः इति वक्तुं न शक्यते। उपन्यासादिभ्यः इत्यत्र आदिशब्दार्थत्वेन परेषाम् अभिमतस्य जक्षत्क्रीडनरोमाणः इत्यादि श्रुत्युदितस्य दक्षिणादेः ब्राह्मत्वनिर्देशविरोधाच्च तेषां ब्राह्मत्वं न स्यात्, तत् पृथक् जीवे अस्ति इति वक्तव्यम्। भेदे भेदे तेषां गुणानां सत्यत्वेन चितितन्मात्रेण इति सूत्रोक्तस्य मुक्तजीवानां चैतन्यमात्रत्वस्य एवमपि इति सिद्धान्तसूत्रे अङ्गीकारविरोधाच्च। किञ्च अत्र किमस्ति अनन्तरं चितितन्मात्रेण प्रथमतः इदं तत्र अधिकरणं बुद्धो अस्ति खलु, ह्यः अस्माभिः चिन्तितं चतुर्थे अध्याये केन रूपेण जीवः आविर्भवति इत्युक्तौ ब्राह्मेण रूपेण आविर्भवति इति जैमिनिपक्षः प्रथमतः उक्तः। तदनन्तरं चितितन्मात्रेण तदात्मकत्वात् चैतन्यमात्रेण शुद्धचैतन्यमात्रेण आविर्भवति इति औडुलोमिपक्षः उक्तः। तदनन्तरम् एवमपि पूर्वभावादविरोधम्, एवमपि वस्तुतः चितितन्मात्रत्वं चेदपि व्यवहाररीत्या तु ब्राह्मं रूपं न विरुध्यते इति तत्र अङ्गीकृतं खलु। एवमपि इति चितितन्मात्रत्वम् अङ्गीकृतं खलु। इदानीं तन्न स्यात्, पारमार्थिकः भेदः नास्ति। नाम भेदः पारमार्थिकश्चेत् तर्हि भेदवत् गुणाः अपि पारमार्थिकाः। नाम द्वितीयं किञ्चित् सत्यम् अङ्गीकृतं भेदः, भेदवत् गुणाः अपि पारमार्थिकाः। गुणाः यदि पारमार्थिकाः तर्हि अङ्गीक्रियते चेत् चितितन्मात्रत्वं वक्तव्यम् अथवा अपहतपाप्मत्वादि गुणवत्वमेव इति अङ्गीकर्तव्यम्। नाम अपहतपाप्मत्वादिकमपि अङ्गीक्रियते, शुद्धचैतन्यमात्रत्वमपि अङ्गीक्रियते, इत्युभयमपि अङ्गीक्रियते इति सत्यत्वपक्षे न सम्भवति। गुणानां सत्यत्वपक्षे चितितन्मात्रत्वमपि अङ्गीक्रियते, अपहतपाप्मत्वादि गुणवैशिष्ट्यमपि अङ्गीक्रियते इति उभयं न सम्भवति। सिद्धान्तपक्षे तु गुणानां मिथ्यात्वात् व्यवहारदृष्ट्या गुणवैशिष्ट्यं पारमार्थिकेन तु चितितन्मात्रत्वम् इत्युभयम् अङ्गीकर्तुं शक्यते। प्रकृते तु गुणानां सत्यत्वात् एवमपि पूर्वभावादविरोधम् इति सिद्धान्तसूत्रेणापि विरोधः आगच्छति। एवमपि इति सिद्धान्तसूत्रे अङ्गीकारविरोधाच्च। सम्पद्याविर्भावस्वेन शब्दात् इत्यधिकरणविरोधाच्च। सम्पद्य आविर्भावः नाम संपद्य नाम ईश्वर रूपं संपद्य आविर्भावः स्वेन शब्दात् स्वेनैव रूपेण आविर्भवति इति। अत्र किमस्ति, अत्र पश्यतु, सम्पद्याविर्भावः स्वेन शब्दात् इत्यधिकरणविरोधाच्च इति। अधिकरणविरोधः कथम् आगच्छति इत्युक्तौ तत्र पश्यतु, तत्र हि स्वेन रूपेण अभिनिष्पद्यते इति श्रुतौ आगन्तुकेन इति आगन्तुना आगन्तुना केनचित् रूपेण अभिनिष्पत्तिः नोच्यते स्वेन शब्दवैयर्थ्यात्। येन रूपेण आगन्तुना स्वयम् अभिनिष्पद्यते तस्य आत्मीयत्वस्य अवक्तव्यत्वात्। तस्मात् आत्मवाचि शब्दोपादानात् नित्यसिद्धेन स्वरूपेणैव अभिनिष्पत्तिर्विवक्षिता, न तु केनचित् धर्मेण इति व्यवस्थापितं भवतु। तत्र सम्पद्याविर्भावः स्वेन शब्दात् इति वर्तते। इदानीं मुक्तस्य किं रूपं, किञ्चित् आगन्तुकं रूपं भवति वा अथवा स्वरूपमेव तस्य लभ्यते वा इति शङ्कायाम् इति क्वचित् अधिकरणे शङ्का कृता। किमिति, मुक्तः आगन्तुकं किञ्चित् रूपं प्राप्नोति वा? आगन्तुकम् इत्युक्तौ
नूतनं जन्यं रूपं नाम एतावत्पर्यन्तम् अस्य स्वरूपं पृथग् वर्तते, मुक्तौ तु तद्रूपं पृथग् वर्तते इति नूतनरूपान्तरनिष्पत्तिः अस्य अङ्गीक्रियते वा? यथा स्वर्गादिलोकं गतस्य जीवस्य भूलोकापेक्षया नूतनं किञ्चित् आगन्तुकं रूपम् आगच्छति, दिव्यं रूपं नाम दैवशरीरम् आगच्छति तस्य, स्वर्गं गतस्य। तथा आगन्तुकं रूपं किञ्चित् आगच्छति वा मुक्तौ इति शङ्कायां स्वेन शब्दात् इति तत्र सिद्धान्ते उक्तः, सिद्धान्तसूत्रे। किं स्वेन शब्दात् नाम स्वेन रूपेण अभिनिष्पद्यते इति। स्वेन रूपेण अभिनिष्पद्यते इत्यत्र स्वेन इति शब्दः प्रयुक्तः खलु। यदि आगन्तुकं नूतनं किञ्चित् रूपम् आगच्छति तर्हि स्वेन रूपेण इति न वक्तव्यं, यतः यदागच्छति तत् स्वीयमेव रूपं भवति, वा न वा? इदानीम् इतः स्वर्गलोकं गत्वा तत्र नूतनं शरीरं किञ्चित् प्राप्नोति चेत् तत् स्वीयमेव शरीरं भवति, अन्यस्य शरीरम् इति न भवति। लोकान्तरं गत्वा तत्र आगन्तुकं रूपं प्राप्नोति चेत् तत् स्वीयमेव रूपम्। अतः स्वेन स्वेन रूपेण अभिनिष्पद्यते इति स्वेन शब्दवैयर्थ्यं भवति। अतः किं वक्तव्यं स्वेन इति शब्दवैयर्थ्यात्? यत् जीवस्य वास्तवं रूपं वर्तते, नित्यसिद्धं वास्तवं रूपं वर्तते, तेनैव रूपेण आविर्भवति इति वक्तव्यं। नाम नूतनं किञ्चित् तत्र नागच्छति जीवे, यत् यत् स्वीयं यद् रूपं वर्तते, नाम वास्तवं यत् स्वरूपं तेनैव रूपेण अभिनिष्पत्तिः इति वक्तव्यम्। इदानीं जीवस्य संसारदशायाम् अपहतपापत्वादिगुणजातं नास्ति, मुक्तौ तु तदागच्छति, नूतनतया आगच्छति इत्युक्तौ सम्पद्याविर्भावः स्वेन शब्दादित्यधिकरणविरोधः। तत्र यथा सिद्धं वास्तवं रूपमेव आगच्छति इत्युच्यते, अत्र तु नूतनम् अपहतपापत्वादिगुणविशिष्टं रूपं किञ्चित् आगच्छति इति वदन्ति इति अत्र विरुद्धमेव आगतं खलु। सिद्धान्ते तु तथा न भवति, यतः यत् ईश्वरं रूपं यद् वर्तते तत् स्वरूपमेव जीवस्य, ईश्वररूपमेव जीवस्य वास्तवं स्वरूपम्। अतः स्वं रूपम् ईश्वरभावमेव प्राप्नोति, न अतिरिक्तम् इति वक्तुं तत्र शक्यते। एवञ्च अयं पक्षः यः द्वैतिपक्षः वर्तते, तत्र पृथक् गुणजातम् उत्पद्यते इति, जीवेश्वरयोर्भेदः पारमार्थिकः, जीवेपि नूतनं गुणजातम् उत्पद्यते, अपदपापत्वादि गुणजातम् उत्पद्यते इति यदुक्तं तद् असङ्गतम् इति उक्तम्। इतोपि तत्र विचारः चलति किञ्चित् ईषदिव। एतावत्पर्यन्तम् अवगतं खलु? तत्र सन्देहाः केऽपि सन्ति वा? अग्रे गच्छामि वा? अवगतं महोदय। भवतु। किञ्च इदम् अभदपाप्मत्वादि जीवस्य मुक्तौ आगन्तुकं चेत्, मुक्तौ आगन्तुकम् अभदपाप्मत्वादि गुणजातम् इत्यङ्गीकारे सम्पद्याविर्भावः इति मुक्तौ आगन्तुकरूपनिषेधेन पराभिध्यानात् तु तिरोहितम् उत्तराच्चेदाविर्भूतस्वरूपस्तु इति अपहदपाप्मत्वादेः बन्धमुक्त्योः बन्धमुक्त्योः तिरोभाव आविर्भाव प्रतिपादनेन च विरोधः स्यात् इति नित्यसिद्धं वाच्यं बन्धस्य मिथ्यात्वं दुर्वारम्। एवञ्च अत्र किमस्ति? सम्पद्याविर्भावस्वेन शब्दात् इत्यत्र किमुक्तं? नूतनं किञ्चित् रूपं नागच्छति इति नूतनरूपप्रतिषेधः कृतः सम्पद्याविर्भावस्वेन शब्दात् इत्यत्र। किञ्च पराभिध्यानात् तु तिरोहितम् इत्यत्र किमुक्तम्? अपहतपाप्मत्वादिगुणजातं जीवे तिरोहितं नाम पूर्वसिद्धमेव तत्, किन्तु तिरोहितं वर्तते। उत्तराच्चेद् आविर्भूतस्वरूपस्तु मुक्तौ तु आविर्भावः भवति, नाम संसारदशायाम् अपहतपाप्मत्वादिगुणजातं तिरोहितं, मुक्तौ तु आविर्भवति इति बन्धमोक्षयोः आविर्भावतिरोभावः तत्र प्रतिपादितः। एवञ्च नूतनं किञ्चित् नागच्छति, विद्यमानमेव तिरोहितं, तदनन्तरम् आविर्भवति इत्युक्तं। सम्यक्। एवञ्च अपहतपाप्मत्वादि बन्धुमुक्त्योः आविर्भावतिरोभाव प्रतिपादनेन च विरोधः स्यात्। इदं सर्वं विरुद्धं स्यात् यदा
जीवस्य मुक्तौ आगन्तुकमिदं सर्वम् आगच्छति। आगन्तुकम् अपदपाप्मत्वादिगुणजातं यदि आगच्छति मुक्तौ, तर्हि इदं सर्वं सूत्रत्रयं विरुध्यते। सम्पद्याविर्भावस्वेन शब्दादिति सूत्रविरोधः, पराभिध्यानात् तु तिरोहितम् इति विरोधः। यतः मुक्तौ नूतनम् उत्पद्यते खलु, नाम इदानीं नास्ति इति। इदानीं नास्ति चेत् तिरोहितम् इति कथं वक्तुं शक्यते? विद्यमानं तिरोहितं भवति, अविद्यमानं तु तिरोहितं न भवति इति अनेन सूत्रेण विरोधः। उत्तरात् चेत् आविर्भूतस्वरूपस्तु, आविर्भावः नाम उत्पत्तिर्न, अपि तु विकासः, विद्यमानस्यैव विकासः इति, तदपि न सम्भवति इति एतत् सूत्र नाम सूत्रत्रयविरोधः आगच्छति। नित्यसिद्धं वाच्यं बन्धस्य च मिथ्यात्वं दुर्वारम्। एवञ्च ततो गत्वा किं किं भविष्यति? इदं सर्वम् अपहतपाप्मत्वादिगुणजातं नित्यसिद्धम्, अज्ञानवशात् तत् तिरोहितम्, एवञ्च बन्धः मिथ्या। नाम अपहतपाप्मत्वादिकं नित्यसिद्धं, नित्यमेव वर्तते, नाम अयं नित्यमुक्तः। नित्यमुक्तत्वेपि अज्ञानवशात् तत्सर्वं तिरोहितमिति कृत्वा अस्य मिथ्याभूतः बन्धः आगतः इत्येव वक्तव्यं भवति। एवञ्च बन्धस्य मिथ्यात्वं दुर्वारम्। नित्यसिद्धम् अपहतपाप्मत्वं हि सर्वदा पाप्मरहितत्वम्। मिथ्यात्वं दुर्वारम् इत्युक्तं खलु, तत् कथं सम्भवति इति इदानीम् ईषद् विचार्यते। अभहतपाप्मत्वं नाम किम् इत्युक्तौ पाप्मराहित्यं। राहित्यम् अभावः, अभावः त्रैकालिकः। एवञ्च पाप्मराहित्यं नाम सर्वदा पाप्मराहित्यम् इति, यदा कदाचित् पाप्मराहित्यम् इति न, सर्वदा पाप्मराहित्यम् इत्यभिप्रायः। नित्यसिद्धम् अपहतपाप्मत्वं हि सर्वदा पाप्मराहित्यं, न च वस्तुतः सर्वदा पाप्मरहिते पाप्मसम्बन्धः तन्मूलकर्तृत्वभोक्तृत्वसम्बन्धो वा पारमार्थिकः सम्भवति। भवतु अपहतपाप्मत्वादिगुणजातस्य जीवे नित्यसिद्धत्वम् अङ्गीक्रियते चेत् बन्धस्य मिथ्यात्वं कथम् आगच्छति इति प्रश्नः। अवगतं? नाम अपहतपाप्मत्वादिगुणजातं जीवे नित्यसिद्धं, नित्यसिद्धं चेत् बन्धस्य मिथ्यात्वं तत् कथम् इत्युक्तौ अत्र विवरणं करोति। नित्यसिद्धम् अपहतपाप्मत्वं नाम किं? अपहतपाप्मत्वं नाम पापराहित्यं। नित्यसिद्धं पापराहित्यम् इत्युक्तौ सर्वदा पाप्मरहितः, नाम जीवः सर्वदा पाप्मरहितः। सर्वदा पाप्मरहिते जीवे कथं कर्तृत्वादिबन्धः आगच्छति? नाम पापवशादेव खलु जन्म। पापरहिते जीवे कथं कर्तृत्वादिबन्धः आगच्छति? भोक्तृत्वं वा कथम् आगच्छति? पाप्मरहिते पाप्मसम्बन्धः तन्मूलकर्तृत्वभोक्तृत्व सम्बन्धो वा पारमार्थिकः सम्भवति। इदं सर्वं पारमार्थिकमिति वक्तुं न शक्यते। सर्वदा पाप्मरहिते जीवे पारमार्थिकः बन्धः, कर्तृत्वभोक्तृत्वादिबन्धः पारमार्थिकः इति वक्तुं न शक्यते, यतः कर्तृत्वभोक्तृत्वादिबन्धः पाप्ममूलकः। पाप्ममूलकः अयं बन्धः पाप्मरहिते जीवे वक्तुं न शक्यते इति। एवञ्च जीवस्य ईश्वराभेदोऽपि दुर्वारः। एवञ्च अततो गत्वा जीवेश्वरयोः अभेदोऽपि वास्तविकः सत्यः इत्येव वक्तव्यम्। श्रुतिबोध्या श्रुतिबोध्या इत्येव वर्तते खलु, तत्र तत्र अक्षरं न दृश्यते। अनन्तरं दुर्वारः इत्युक्तौ श्रुतिबोध्या इत्येव वर्तते। भवतु। श्रुतिबोध्य तदभेद विरोधि बन्धस्य सत्यत्वाभावात्। तत्र किमस्ति? श्रुतिबोध्य तदभेद विरोधि बन्धस्य सत्यत्वाभावात्। श्रुत्या किमुच्यते? जीवेश्वरयोः अभेदः उच्यते। जीवेश्वरयोः अभेदे सति तद्विरुद्धः यः बन्धः, नाम जीवेश्वराभेद विरुद्धः अयं बन्धः, यतः जीवेश्वरयोर्भेदे सत्येव बन्धः आगच्छति। एवञ्च श्रुत्युक्तत्वाद् अभेदः सत्यः, तद्विरुद्धः बन्धः मिथ्याभूतः इत्येव आगच्छति। एवञ्च जीवस्य अन्यथा संसारिणी नित्यसिद्ध सत्यसंकल्प तिरोधानोक्त्ययोगाच्च। बन्धस्य सत्यत्वे सत्यसंकल्पत्वादिकं नाम नित्यसत्यसंकल्पत्वादिकं
तिरोहितम् इत्यपि वक्तुं न शक्यते। न हि जीवस्य संसारदशायाम् अनुवर्तमानः यत्किञ्चित् अर्थगोचरः कश्चित् अस्ति अवितथसङ्कल्पतः सङ्कल्पः तिरोहितः इति परैः अपि इष्यते। न हि जीवस्य संसारदशायाम् अनुवर्तमानः यत्किञ्चिदर्थगोचरः कश्चिदस्ति अवितथसङ्कल्पः तिरोहितः इति परैरपि इष्यते। किन्तु ईश्वरस्य यन्नित्यसिद्धं निरवग्रहं सत्यसङ्कल्पत्वं तदेव जीवस्य संसारदशायाम् ईश्वराभेद अनभिव्यक्त्या स्वकीयत्वेन अनवभासमानं तं प्रति तिरोहितम् इत्येव समर्थनीयम् इति घट्टकुट्टी प्रभावृत्तान्तः। नाम घट्टकुट्टी प्रभावृत्तान्तः इति ज्ञायते खलु। घट्टकुट्टी इत्युक्तौ टोल् गेट्। नाम टोल् गेट् तः गन्तव्यं चेत् तत्र धनं दत्वा गन्तव्यम्, अथवा तत्र चेकिङ्ग् इत्यादिकं भवति, क्लेशः भवति। अतः कश्चन वणिक् किं कृतवान्, अत्र धनं कुतः दातव्यम् इति अरण्ये गत्वा मार्गान्तरेण कथञ्चित् टोल् गेट् क्रास् कृत्वा गच्छामि इति चिन्तयित्वा रात्रौ अरण्ये प्रविश्य आरात्रि अरण्ये अटित्वा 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 पुनः प्रभाते तत्र टोल् गेट् समीपे एव आगतः। नाम सर्वम् अटित्वा पुनः तत्रैव आगतः, अग्रे न गतः। एवञ्च सर्वम् अटित्वा प्रभाते पुनः तत्रैव आगत्य धनं दत्वा गन्तव्यं भवति। एवमेव एतेषामपि स्थितिः एवमेव सञ्जातं। कुतः इत्युक्तौ जीवेश्वरयोः भेदः अङ्गीकृतः, वास्तविकः भेदः इति। जीवेश्वरयोः वास्तविकः भेदः अस्ति अङ्गीकृत्य जीवे सत्यसङ्कल्पत्वम् अस्ति वा न वा, विद्यमानं तिरोहितम् इत्यस्य कः अभिप्रायः इति पृष्टे किं वक्तव्यं? तत्र अस्ति जीवे सत्यसङ्कल्पः वर्तते, विद्यमानं तत् तिरोहितम् इति परैरपि वक्तुं न शक्यते। यतः सङ्कल्पः नाम किमस्ति, नाम इदानीम् अबाधपापत्वं नाम पाप्मराहित्यम्, अभावरूपम्। अतः तथा वर्तते, वस्तुसद् वर्तते इति वक्तुं शक्यते। किन्तु सत्यसङ्कल्पः इत्युक्तौ सङ्कल्पो नाम कः? सङ्कल्पो नाम काचित् भावना, इच्छाविशेषः। इदानीम् इच्छाविशेषः सविषयिकः, सविषयिकः अयम् इच्छाविशेषः सङ्कल्परूपः जीवे तिरोहितं वर्तते इति कथं वक्तुं शक्यते? विद्यमानः सङ्कल्पः कथं तिरोहितः भवति? इदानीं मम इच्छा वर्तते, किन्तु कीदृशी इच्छा इति अहं न जाने इति केचन वदति वा? मम इच्छा वर्तते, कीदृशी इच्छा भोः? कुत्र किमपि भोक्तव्यमिति इच्छा वा, सिनेमा गन्तव्यमिति इच्छा वा, क्रीडायाम् इच्छा वा, किमस्ति इच्छा, IPL द्रष्टव्यमिति इच्छा वा इति पृच्छति चेत् मम ईदृशी इच्छा वर्तते इति वक्तव्यं। मम इच्छा वर्तते, किन्तु कीदृशी इच्छा इति न जाने, तत् तिरोहितम् इति कोऽपि वक्तुं शक्यते वा? न कोऽपि वक्तुं तथा शक्नोति। यतः सविषयिणी इच्छा सर्वदा साक्षिप्रत्यक्षविषया सर्वदा भाति। नाम विद्यमानं चेत् भात्येव, नाम अज्ञायमाना इच्छा इति नैव भवति। एवञ्च सत्यसङ्कल्पत्वमपि किञ्चित् विषयिकं सत्यसङ्कल्पत्वं जीवे विद्यमानं तिरोहितम् इति परैः अपि अङ्गीकर्तुं न शक्यते। तर्हि सूत्रे उक्तं खलु तिरोहितं नाम सत्यसङ्कल्पत्वादिकं जीवे तिरोहितं वर्तते इति सूत्रे उक्तं। तर्हि तिरोधानं कथं वक्तव्यम् इत्युक्तौ एवं वक्तव्यम्, अपहतपापत्वादिकम् एवं सत्यसङ्कल्पत्वम् इत्यादिकं सर्वमपि, अपहतपापत्वं वा सत्यसङ्कल्पत्वं वा, इदं सर्वमपि ईश्वरे वर्तते। इदानीं तादृश ईश्वराभेदः जीवे तिरोहितः। किं तिरोहितं? सत्यसङ्कल्पत्वं साक्षात् न तिरोहितं जीवे, अपि तु ईश्वरे यत् सत्यसङ्कल्पत्वादिकं वर्तते तादृश ईश्वराभेदः जीवे तिरोहितः। एञ्च ईश्वराभेदस्य तिरोहितत्वात् सत्यसङ्कल्पत्वं तिरोहितम् इति अर्थादुच्यते। तत्र अवगतं खलु? आशयः अवगतः? एवञ्च अन्ततो गत्वा तैरपि किं वक्तव्यं?
ईश्वरे विद्यमानं सत्यसङ्कल्पत्वादिकं तदभेदतिरोधानात् ईश्वरे विद्यमानमपि तिरोहितमित्युच्यते सूत्रे तथैव उच्यते इति वक्तव्यं। तर्हि पारमार्थिकः अभेदः जीवेश्वरयोः पारमार्थिकः भेदः इत्यङ्गीकृत्य अन्ततो गत्वा अभेदः वक्तव्यः जीवेश्वरयोः इति घट्टकुट्टी प्रभावृत्तान्तः आगतः। अवगतः खलु अयं विषयः? एकवारं आं पठामि। महोदय। हा। किन्तु ईश्वरस्य यन्नित्यसिद्धं निरवग्रहं सत्यसङ्कल्पत्वं तदेव जीवस्य संसारदशायाम् ईश्वराभेदानभिव्यक्त्या स्वकीयत्वेन अनवभासमानं तं प्रति तिरोहितम् इत्येव समर्थनीयम् इत्येव वक्तव्यं येन केनापि। इति अन्ततो गत्वा किमस्ति, घट्टकुटी प्रभावृत्तान्तः जातः, तैरपि तथैव वक्तव्यमिति कृत्वा। ननु अपहतपाप्मत्वं न पाप्मविरहः किन्तु पाप्महेतुकर्माचरणेऽपि पापोत्पत्तिप्रतिबन्धकशक्तियोगित्वम् इति। न तस्य नित्यसिद्धत्वेन बन्धस्य मिथ्यात्वप्रसङ्गः। एवं सत्यसङ्कल्पत्वमपि शक्तिरूपेण निर्वाच्यम् इति न ईश्वराभेदप्रसङ्गः इति चेत् अवगतं खलु? अपहतपाप्मत्वं नाम पाप्मराहित्यम् इति न, अपि तु पापहेतुकर्माचरणेऽपि पापोत्पत्तिप्रतिबन्धकशक्तिमत्वं। शक्तिमत्वं नाम एतादृशशक्ति-अङ्गीकारे मिथ्यात्वं नापेक्षितं, न वक्तव्यम्। एवं सत्यसङ्कल्पत्वमपि शक्तिमत्वमेव इति तथा अङ्गीकुर्मः। इदानीम् ईश्वराभेदः न वक्तव्यः, बन्धस्य मिथ्यात्वं वा न वक्तव्यम् इति चेत् तत्र उच्यते मैवम् एवं शब्दार्थकल्पने प्रमाणाभावात्। नाम अपहतपापत्वं नाम तादृशशक्तिमत्वम् इति कीदृश अप्रामाणिकतया कथं शब्दार्थः कल्प्यते? न हि पापजननप्रतिबन्धिका शक्तिः संसाररूपपरिभ्रमणदशायां पापानुत्पत्त्यर्थं कल्पनीया, तदानीं तदुत्पत्तेः इष्टत्वात्। विद्योदयप्रभृति तु विद्यामाहात्म्यादेव अश्लेषः तदधिगमे उत्तरपूर्वाघयोरश्लेषु विनाशौ तद्व्यपदेशादिति सूत्रेण दर्शितः। तत एव मुक्तावपि अश्लेषः उपपद्यते इति व्यर्था शक्तिकल्पना। किञ्च एतादृशशक्तिकल्पना अपि अनर्थिका, यतः संसारदशायां सा शक्तिः उपयुज्यते वा इत्युक्तौ नोपयुज्यते इत्येव वक्तव्यम्। नाम पाप्माचरणेऽपि प्रतिबन्धिका शक्तिः जीवे वर्तते चेत् तर्हि यत्किमपि जीवः करोति तस्य पाप्मा नोदेति इति स्यात् खलु। किन्तु संसारदशायां तदिष्टं। संसारदशायां यद्यत् करोति तत् प्रयुक्तं पुण्यं पापं वा प्राप्नोति इति वक्तव्यं। तत्र प्रतिबन्धिका शक्तिः कार्यं करोति इति न वक्तव्यं। तर्हि संसारदशायां शक्तेः उपयोगो नास्ति। मुक्तिदशायाम् उपयोगः वर्तते वा इत्युक्तौ मुक्तिदशायां पाप्मा नैव उत्पद्यते, न पापोत्पत्तेः प्रसक्तिरेव नास्ति। प्रसक्तिः वर्तते चेत् प्रतिबन्धकः अपेक्षते खलु। इदानीं जलाशयः कदा स्थाप्यते? नाम इदम् अस्ति खलु, ड्याम् कदा निर्मीयते? जलम् आगच्छति चेत् तत् प्रतिबन्धार्थं ड्याम् स्थापनीयम्। जलमेव नागच्छति, अरब् कंट्रीस् मध्ये गत्वा अथवा राजस्थान तत्र मृण्मयं भवति खलु, तत्र ऊषरमयदेशे ड्याम् निर्मीयते इत्युक्तौ कः इन्वेस्ट्मेंट् करोति? कोऽपि न करोति। कुतः? तत्र जलमेव नागच्छति, तत्र कुतः ड्याम् स्थापनीयं? न कर्तव्यं खलु। अतः नाम इदानीं किमस्ति, तदधिगमे उत्तरपूर्वाघयोरश्लेषविनाशौ तद्व्यपदेशादिति सूत्रभाष्ये अस्माभिः पठितं खलु। तदधिगमे ब्रह्माधिगमे सति नाम ब्रह्मज्ञाने सति उत्तरपूर्वाघयोरश्लेषविनाशौ पूर्वं कृतस्य पूर्वकृतकर्मणः नाशः, उत्तरं भविष्यमाणकर्मणः अश्लेषः। अश्लेषः नाम सम्बन्धाभावः, नाम पाप्मसम्बन्धः एव न भवति, नाम पुण्यपापोभयसम्बन्धः न भवति इति। अनेनैव न्यायेन मुक्तावपि पाप्मसम्बन्धाभावसिद्धौ तत्र प्रतिबन्धकः न कल्पनीयः भवति इति सूत्रेण दर्शितः। तत एव मुक्तावपि अश्लेषः उपपद्यते इति व्यर्था शक्तिकल्पना।
संसारे संसारे उपयुज्यते इति न वक्तव्यं। नाम संसारे तादृश पापोत्पत्तिप्रतिबन्धिका शक्तिः उपयुज्यते इति न वक्तव्यं। तत्र तु मुक्तौ तु नापेक्षितम्, अपेक्षैव नास्ति, अतः व्यर्था शक्तिकल्पना। तस्मात् उदाहृत श्रुतिसूत्रानुसारिभिः मुक्तजीवानां यावत् सर्वमुक्ति वस्तुसत् चैतन्यमात्रत्व अविरोधी बद्धपुरुषाविद्याकृत निरवग्रहैश्वर्य तदनुगुण गुणकलाप विशिष्ट निरतिशयानंद स्फुरण समृद्ध निस्संधिबंध निस्संधिबंध परमेश्वर भावापत्तिः आदर्तव्या। वाक्यमिदम् अवगम्यते इत्येव चिन्तयामि। नाम श्रुतिसूत्रानुसारिभिः किं कर्तव्यम् इत्युक्तौ मुक्तजीवाः ईश्वरभावं प्राप्नुवन्ति। वस्तुतः चैतन्यस्वरूपं शुद्धचैतन्यस्वरूपं वस्तुतः प्राप्नुवन्ति चेदपि तदविरुद्धं यत् ईश्वरं रूपं बद्धपुरुषसम्बन्धाविद्याकल्पितम् ईश्वररूपं तत् चैतन्यमात्रत्व अविरोधि वस्तुसच्चैतन्यमात्र अविरोधि रूपं तत्। नाम भावोऽपि वर्तते, बद्धपुरुषसम्बद्धाविद्याकल्पित ईश्वररूपमपि वर्तते। यावत् सर्वमुक्ति एतादृशं रूपम् अङ्गीकर्तव्यम्। एवञ्च निस्सन्धिबन्धम् ईश्वरभावः, नाम ईश्वरे ऐक्यमेव, सायुज्यादिमुक्तिः नास्ति। पुराणेषु प्रसिद्धं खलु सालोक्य सायुज्यादि मुक्तिः नास्ति, अपि तु ऐक्यमेव साक्षात् इति वक्तव्यं। निर्तिशयानन्दस्फुरणं निरवग्रहमैश्वर्यम् इत्यादिकमेव तत्र अङ्गीकर्तव्यम् इति। एतावत्पर्यन्तं सिद्धान्तलेशसङ्ग्रहः समाप्तः। तत्र विद्वद्गुरोः विहितविश्वजिदध्वरस्य श्रीसर्वतोमुख महाव्रत याजिसूनोः श्रीरङ्गराजमुखिनः भवतु। इदं सर्वं प्रार्थनाश्लोकमात्रम्। अतः अत्र स्थापयामः। अवगतं खलु एतावत्पर्यन्तं यत् जातं तत् सर्वं अवगतं खलु? आम्। अन्तिमं वाक्यमपि अवगतं खलु? महद्वाक्यं वर्तते खलु, बृहद्वाक्यं। तद् वक्तव्यं वा एकवारम्, अन्तिमं वाक्यम्? आम्, एकवारं वदतु महोदय। तस्मात् उदाहृत श्रुतिसूत्रानुसारिभिः, एतावत्पर्यन्तं श्रुतयः उक्ताः, सूत्राण्यपि उक्तानि। श्रुतिसूत्रानुसारिभिः किं कर्तव्यम्? ये केचन भवन्ति चेत्, नाम वेदाः न प्रमाणम् इति बौद्धाः वदन्ति चेत् तेषां गतिः भवतु। ये तु वैदिकाः सन्ति, श्रुत्यनुसारिणः सूत्रानुसारिणश्च, तैः किं वक्तव्यम् इत्युक्तौ मुक्तजीवानां यावत्पर्यन्तं सर्वमुक्तिः न भवति तावत्पर्यन्तं वस्तुसत् चैतन्यमात्रत्व विरोधि, वस्तुसत् चैतन्यमात्र अविरोधि, वस्तुसत् चैतन्यमात्रत्वं नाम मुक्तस्वरूपं किमस्ति इत्युक्तौ चैतन्यमात्रत्वमेव, इदमेव वस्तुस्थितिः। मुक्तः शुद्धचैतन्यभावं प्राप्नोति इति वस्तुस्थितिः। एतादृशवस्तुस्थित्यविरोधि, वस्तुसत् चैतन्यमात्रत्व अविरोधि यत् बद्धपुरुषाविद्याकृत, बद्धपुरुषीया या अविद्या, इयम् अविद्या ईश्वरस्य अविद्या नास्ति, ईश्वरस्य अज्ञानं नास्ति, नाम बद्धपुरुषसम्बद्धा अविद्या। एवञ्च तादृश अविरोधि बद्धपुरुषाविद्याकृत निरवग्रहैश्वर्य तदनुगुण गुणकलाप विशिष्ट बद्धपुरुषकृतं किं वर्तते, न बद्धपुरुषाविद्याकृतं, बद्धपुरुषीय अविद्याकृतं ईश्वरे कृतं किमस्ति? निरवग्रहम् ऐश्वर्यम्। ऐश्वर्यं नाम ईश्वरत्वं, परिपालना सामर्थ्यम्। इदानीं राज्ञः भवन्ति, एतावत्पर्यन्तं भवताम् अधीने भवति, एतावत्पर्यन्तं भवताम् अधीने। इदानीं इंडिया प्रैम् मिनिस्टर् अस्ति, मोदीजी वर्तते, तस्य वाक्यं कियत् पर्यन्तं चलति? केवलम् इंडिया पर्यन्तमेव चलति।
ततः बहिर्गम्यते चेत् पाकिस्तान् मध्ये न चलति, यतः तेषां सावग्रहम् ऐश्वर्यम्। उदाहरणरूपेण वदामि, ऐश्वर्यम् ईश्वरभावः परिपालना सामर्थ्यं परिमितं वर्तते, किन्तु अस्य निरवग्रहम् ऐश्वर्यं समस्तं परिपालयति इति। एवञ्च निरवग्रहम् ऐश्वर्यमपि इदं बद्धपुरुषीय अविद्या कृतम्। ऐश्वर्य तदनुगुण गुणकलाप, नाम तदनुगुणं गुणकलापः, तदनुगुणः गुणकलापः कः? निरवग्रह ऐश्वर्यम् अपेक्षते चेत् अपहतपाप्मत्वं सत्यसङ्कल्पत्वम् इत्यादिकं सर्वम् अपेक्षते, गुणाष्टकं, पूर्वोक्तगुणाष्टकं सर्वम् अपेक्षते। एवञ्च निरवग्रह ऐश्वर्य तदनुगुण गुणकलाप विशिष्ट निरतिशयानन्दस्फुरण। एवञ्च मुक्तौ इदमपि अपेक्षितं खलु, मुख्यं खलु। आनन्दः एव नास्ति चेत् कुतः मोक्षः? अतः निरतिशयानन्दः, यस्मात् अतिशयः न भवति सः निरतिशयः। नाम इदानीम् अस्माकं लौकिकानां यः आनन्दः लभ्यते सः सातिशयः। नाम तस्मादपि तस्मादपि उपरि कश्चन अतिशयितः आनन्दः कश्चन भवति। इदानीं 100 रूप्यकं लभ्यते चेत् एकः आनन्दः, 1000 रुपीस् लभ्यते चेत् इतोपि आनन्दः, कोटिरूप्यकं लभ्यते चेत् इतोपि, तत्र आनन्दस्य परिसमाप्तिर्भवति वा? इतोपि इतोपि इतोपि। एवञ्च लौकिकः आनन्दः सर्वोपि सातिशयः, अतिशयेन सह वर्तते। अयं तु आनन्दः निरतिशयः, तदपेक्षया अतिशयः कोऽपि न भवति, स एव अन्तिमः आनन्दः। तत्र आनन्दवल्याम् अन्ते तदेव खलु प्रतिपादितम्, अन्तिमः तदपेक्षया आनन्दः अतिरिक्तः नास्ति इति कृत्वा निरतिशयानन्दस्फुरणं भवति। स्फुरणं नास्ति चेत् मोक्षः न भवति, तदपि चिन्तितम् अस्माभिः। च निरतिशयानन्दस्फुरण समृद्ध निस्सन्धिबन्धम् ईश्वरभावापत्तिः। नाम इदं समृद्धतया यत्र वर्तते इदं सर्वं परमेश्वरे, तादृशपरमेश्वरेण सह निस्सन्धिबन्धम् अभेदः। नाम नाम सालोक्यरूपम् ऐक्यम् इत्यादिकं किमपि नास्ति, साक्षादैक्यं, निस्सन्धिबन्धम् ईश्वरभावं। नाम साक्षात् ईश्वर एव भवति, तत्र ईश्वरलोकवासित्वं वा ईश्वरेण सारूप्यं स्वरूपता इति उच्यते। नाम तथैव रूपम् अन्यद्रूपं किञ्चित् आगच्छति इति, तथापि वा न भवति, साक्षात् ईश्वर एव भवति इति निस्सन्धिबन्धं परमेश्वरभावापत्तिः आदर्तव्या तैः अनुसारिभिः, वेदानुसारिभिः एवमेव अङ्गीकर्तव्या इति। भवतु, इदम् अवगतं खलु वाक्यं? आं महोदय। सर्वस्यापि जिस्ट् वर्तते, एतावता कृतस्य विचारस्य फलमिदम् इति अत्र अस्मिन् वाक्ये दर्शितम्। अतः बुद्धौ स्थापयतु इदं वाक्यं। तर्हि अत्र स्थापयामः। सिद्धान्तरीतिषु मया भ्रमदूषितेन स्यात् अन्यथापि लिखितं यदि किञ्चिदस्य संशोधने सहृदया सदा भवन्तु सत्सम्प्रदाय परिशीलन निर्विशङ्काः। भवतु, मया लिखितं खलु इदं सर्वं, मल्लेखने कदाचित् क्वचित् दोषाः स्युः, तर्हि सहृदयाः किं कर्तव्याः इत्युक्तौ अत्र क्वचित् दोषाः सन्ति चेत् तत् सम्यक् कुर्वन्तु। नाम दोषान् अन्यथा कृत्वा, नाम सम्यक् कुर्वन्तु, तस्य करेक्ट् कुर्वन्तु इति वदन्ति। तावत् शक्तिः अस्माकं भवति चेत् रीत्यन्तरं भवति। भवतु, नाम एतेषां विनयप्रदर्शनेनैव ग्रन्थस्य परिसमाप्तिः अत्र स्थापयामः इति सिद्धान्तलेशसङ्ग्रहे 4थः परिच्छेदः। भवतु। यथाग्नेर्दाहिका शक्ति
रामकृष्णे स्थिता हि या सर्वविद्यास्वरूपां तां शारदां प्रणमाम्यहम्। सा